श्रीलक्ष्मीरमणं नौमि गौरीरमणरूपिणं स्फोटरूपं यतः सर्वं जगदेतद् विवर्तते भूषणसारः लकारार्थनिर्णयः। अद्य दर्पणव्याख्यायां ह्यः कश्चन अनुच्छेदः अस्माभिः दृष्टः। एवञ्च वर्तमानत्व आक्रान्तक्रियाणां स्पष्टमेव अप्रत्यक्षत्वं ततः उपलभ्यते। वर्तमानत्वाक्रान्तक्रियाणाम् इत्युक्ते वर्तमानत्वविशिष्टक्रियाणां अस्माकं सामान्यभाषायां तावत् वर्तमानक्रियाणाम् इत्यर्थः। वर्तमानत्वाक्रान्तक्रियाणां वर्तमानत्वरूपेण धर्मेण आक्रान्ताः याः क्रियाः इत्युक्ते वर्तमानकालीनाः इत्यर्थः। वर्तमानत्वाक्रान्तक्रियाणाम् अप्रत्यक्षत्वं तत् स्पष्टमेव। कुत्र स्पष्टं? पूर्वतनपाठे स्पष्टं। तर्हि पश्यमृगो धावति इत्यादौ मृगस्य धावनं पश्य इति तत्र पश्यतु, मृगस्य वर्तमानत्वाक्रान्तधावनं पश्य इत्यर्थः। तत्र कुतः धावति इति लट्लकारः प्रयुज्यते। एवञ्च मृगस्य धावनं पश्य इत्युक्ते भूतकालिकधावनं पश्य इति नार्थः। वर्तमानकालिकधावनं पश्य इत्येव वक्तव्यम् अस्माभिः। धावति इति प्रयुक्तम्। एवञ्च वर्तमानत्वाक्रान्तधावनक्रियायाः दर्शनविषयत्वम् इत्युक्ते प्रत्यक्षविषयत्वं। प्रत्यक्षविषयत्वं तेन वाक्येन उच्यते किल, प्रतिपाद्यते किल। तत् कथम्? इदानीं तावत् अस्मिन् वाक्ये तावत् अप्रत्यक्षत्वम् इत्युक्तं। पश्यमृगो धावति इति प्रयोगः प्रत्यक्षत्वे सत्येव प्रयोगः घटते। तत् कथम् इति पृष्टं। तस्य समाधानद्वयम् उक्तं। तत्र दृशिः ज्ञानार्थकः इति एकं समाधानं, धावतिः धातोः तावत् फलम् अर्थः इत्येवं स्वीकृतम्। तदनन्तरम् अन्यः इदं वाक्यं मया त्यक्तं ह्यः। किञ्च अवयवस्य प्रत्यक्षत्वे प्रकृतः कटमित्यादौ अवयवातीतत्वेन समुदायातीतत्वमादाय ताद्युपपादनवत् अवयवप्रत्यक्षत्वेन समुदायप्रत्यक्षत्वमादाय परोक्षे इत्यस्य चारितार्थ्ये भाष्यस्थपूर्वपक्षस्य निर्दलत्वापत्तिः इति एका आपत्तिः प्रदर्शिता। इदानीं पूर्वपीठिकामहं वदामि। तत्र तस्मिन् शास्त्रे कश्चन सम्प्रदायः, काचन परिपाटी, काचन शैली, कश्चन क्रमः विद्यते। कः क्रमः, का परिपाटी, का शैली, कः सम्प्रदायः इत्युक्ते, यः इदानीं व्याख्याता विद्यते तस्य वाक्यं पूर्वतन आचार्याणां वाक्यस्य विरुद्धः न स्यात्, विरुद्धं न स्यात् तस्य वाक्यं। तत्रापि पूर्वतन आचार्याः यदि प्रामाणिकाः इत्युक्ते कः अर्थः? कदापि केनापि प्रकारेण तेषां वाक्यम् असत्यं न भवति। ते किमित्युच्यन्ते? प्रामाणिकाः। अवगतं वा? तर्हि प्रामाणिकानां वाक्यात् वाक्यार्थात् वा अस्माकं वाक्यम् अस्माकं वाक्यार्थः वा विरुद्धः वा न स्यात्। एवं सम्प्रदायः सर्वत्र शास्त्रे। इदानीं पश्यतु, किमर्थम् एवम् अतीव आग्रहेण अवयवस्य प्रत्यक्षविषयत्वं न भवति इति वारं वारं वदति। अवयवस्य अपि समुदायस्य प्रत्यक्षविषयत्वं न भवति इत्युक्ते तद् अङ्गीकरोमि। किं कारणं? समुदायः इत्युक्ते अवयवानां बहूनां समुदायः। अत्र केषाम् अवयवानां समूहः इति पृष्टे क्रियाणाम् अवयवानां समुदायः इति वक्तव्यं। सर्वाः अपि क्रियाः क्षणिकाः। एकं क्षणम् अतिरिच्य अथवा क्षणद्वयम् अतिरिच्य स्थातुं न प्रभवन्ति।
एकं क्षणम् अथवा क्षणद्वयं किमपि भवतु, प्रथमक्षणे उत्पद्यते, द्वितीयक्षणे तिष्ठति इति स्वीकुर्मः, तृतीयक्षणे वस्तुतः नश्येदेव, तदेव क्षणस्थायी इति उच्यते। एवञ्च तर्हि एकस्मिन् क्षणे बहूनां स्थितिः न भवति इत्युक्ते, यदि स्थितिः न भवति तर्हि समुदायः न भवति। अतः समुदायस्य अप्रत्यक्षत्वम् इत्युक्ते अङ्गीकरोतु, अवयवस्यापि अप्रत्यक्षत्वमेव इति आग्रहेण वदसि किल, वैयाकरणाः वदन्ति किल, तत् किमर्थम् इति पृच्छन्ति। अवगतं वा प्रश्नः? तदानीं वदति, ननु एडत कुडुता मडत पुडिपाன்ற மாதிரி यदि कुत्रचित् अवकाशं वयं दद्मः तदानीं समूलस्य नाशं कुर्युः केचन। कथमित्युक्ते वदति, भाष्यविरोधः भवति इति वदति। किं भाष्यविरोधः कः इति पृष्टे वदति, पश्यतु, एकः प्रयोगः विद्यते, प्रामाणिकः प्रयोगः। कटं प्रकृतः इत्युक्ते, कटः नाम वयं द्रविडभाषायां पाय् इति वदामः, कटः, अथवा आङ्ग्लभाषायां मैट् इति वदामः वा, मैट्। कश्चन तावत् कटं करोति, कटं करोति इत्युक्ते क्रीधात्वर्थः कः, उत्पत्त्यनुकूलव्यापारः। एवञ्च कटं करोति इत्यत्र तस्मिन् कर्मकार्ये व्यापारः अस्ति, तेन व्यापारेण उत्पत्तिः इति फलं भवेत्, सा च उत्पत्तिः कुत्र भवेत्, कटे भवेत्। अतः कटः कर्मकारकं, कटं करोति। इदानीं करोति इति लट्लकारः। एवञ्च नववादने कर्तुम् आरब्धवान्, दशवादने एव परिसमाप्तिः भवति, दशवादने एव उत्पत्तिः सम्पूर्णा भवेत्। एवञ्च दशवादने एव उत्पत्तिरूपफलं सम्पूर्णं भवति, तदानीमेव सम्पूर्णम् उत्पत्तिरूपं फलं प्रति कटः आश्रयः भवितुमर्हति। तर्हि नववादने कटं करोति इति कथनम् उचितं वा न वा? अयं तावत् अत्र विद्यमानः न, प्रसङ्गात् अहं वदामि, नैव भवति किल। त्वया किमुक्तं, फलाश्रयः एव किल कर्म, तर्हि नववादने फलाश्रयत्वं नास्ति कटे। तर्हि कटं करोति इति कथं वा कटः कर्मकारकं, कथं वा तत्र कर्मणि द्वितीया, कथं वा प्रयोगः, प्रश्नः। तदानीं वदति, नमो नववादने यदा कटं कर्तुम् आरब्धवान्, तस्मिन्नेव क्षणे अथवा तस्मिन्नेव निमेषे यदा सम्पूर्णस्य व्यापारस्य व्यापारसन्ततिः, व्यापारसन्तानः, व्यापारसमुदायः, तस्मिन् समुदाये एकं व्यापारं करोति किल, तस्मात् एकस्मात् व्यापारात् एकं फलांशः इति वदामः, सम्पूर्णफलं विद्यते किल, तत्र एकः अंशः वस्तुतः उत्पद्येते किल। सम्पूर्ण उत्पत्तिरूपं फलं तावत् दशवादने एव उत्पद्येत, परन्तु नववादने यदा किञ्चित् करोति, इदानीम् अधिश्रयणे कृते अपि सम्पूर्णफलं प्रति, पश्यतु, सम्पूर्णं फलं दशवादने उत्पद्यते किल, साक्षात् टन् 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 इति दशवादने जाते झटिति आकाशात् फलम् आगच्छति वा? न। एकैकस्मात् अपि अवयवव्यापारात् किञ्चित् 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 फलस्य उत्पत्तिः भवति। एवञ्च उत्पन्नानाम् अवयवभूतानां फलानां समुदायः, इदानीम् एवं चिन्तयतु, एकम् उत्पत्तिरूपं फलं विद्यते, तत्र 100 अंशाः सन्ति, 100 कूरुगळ्। तर्हि 19 तावत् 99 अंशाः तदानीं पूर्णाः भवेयुः। दशवादने जाते एकः नूतनः अंशः आगच्छेत्, तर्हि 100 इति
पूर्णः उत्पत्तिरूप अंशः फलांशः भवति एवमेव अङ्गीकर्तव्यं व्यापारानन्तरं झटिति आगच्छति इति कोऽपि न अङ्गीकरोति लाजिकलि यदि कश्चन चिन्तयेत् किञ्चित् एवं यागे अपि एवमेव किल ते अङ्गीकुर्वन्ति प्रधानयागः विद्यते तत्र पूर्व अङ्गकलापः अस्ति उत्तराङ्गकलापः अस्ति तत्र पूर्वाङ्गत्वेन बहूनि अङ्गानि सन्ति आचमनं करोति आचमनात् एकम् अपूर्वं तदनन्तरं कुट्टनं करोति तस्मात् एकम् अपूर्वं किञ्चित् अपूर्वं तदानीं एतेषां सर्वेषां किं संयोगः तदनन्तरं फलम् एवमेव किल ते अपि वदन्ति तद्वत् आरम्भे अपि एकक्षणव्यवधानं स्वीकरोतु इत्युक्ते साक्षात् 9 वादने व्यापारः एकनिमेषाधिक9 किञ्चित् फलम् उत्पद्येत तस्य फलस्य आश्रयः कः स एव तण्डुलः अथवा स एव कटः अत एव आरम्भे कृते कश्चन अंशः आरम्भिச்சிட்டியா अस्माभिः कदाचित् दृष्टिगोचरः भवेत् कश्चन अंशः நம்ம பார்க்கலாம் இல்லடா கொஞ்சம் மண்ணு பிடிக்க ஆரம்பிச்சிட்டான் அப்படின்னு சொல்கிறோம் நான் இல்லையா பாய் வந்து இந்த கோரையெல்லாம் கொண்டு வந்து பின்ன எடுத்துகிட்டு வந்து போட்டுட்டான் போதும் அப்போ ஒரு अंशं நம்ம பார்க்கணும் अवगतं वा तर्हि कञ्चन अंशम् आदाय वयं किं वदामः वयं कटम् इति तत्र कर्मत्वं स्वीकुर्मः उत्पत्तिरूपफलस्य आश्रयः इति कृत्वा कर्मत्वम् अथवा यदि किञ्चिदपि नास्ति तदानीं बुद्ध्या एकं फलं वयं स्वीकुर्मः बुद्ध्या यत् फलं स्वीकृतं तस्य फलस्य आश्रयः अयं कटः इति निश्चित्य कटः इति यः पदार्थः सः पदार्थः एतावत्पर्यन्तं न निष्पन्नः पश्यतु इदानीं तण्डुलं पचति कटं करोति इत्यस्य च भेदः अस्ति तण्डुलं पचति इत्यत्र तण्डुलाः पूर्वमेव सिद्धाः सिद्धेषु तण्डुलेषु विक्लित्तिरूपं फलं तत्र आगच्छति परन्तु कटं करोति इत्यत्र कटपदार्थः एव न सिद्धः एवञ्च तत्र 10 वादने उत्पत्तिरूपफलं तस्य आश्रयः कटः इत्येतदुभयं सिद्धं भवति 10 वादने तादृशनिर्वर्त्यं च विकार्यं च प्राप्यं चेति त्रिधा मतं कर्मकारकं त्रिविधं निर्वर्त्यं कर्म विकार्यं कर्म प्राप्यं कर्म निर्वर्त्यं कर्म इत्युक्ते उत्पत्तिसमाप्त्यनन्तरं फलं भवति तेन फलेन साकमेव कर्म अपि भवेत् ततः पूर्वं कर्म न सिद्ध्येत् अतः तादृशकर्मणः निर्वर्त्यं कर्म इति नाम विकार्यं कर्म नाम तत् कर्मकारकं सः पदार्थः पूर्वं भवेत् तत्र विकारः भवेत् तण्डुलवत् प्राप्यं नाम किम् इत्युक्ते एतदुभयं नास्ति तत्र निर्वर्त्यकर्मणि 10 वादने उत्पत्तिरूपं फलं तस्य फलस्य आश्रयः एतदुभयं वयं प्रत्यक्षीकुर्मः तण्डुलं पचति इत्यत्र 10 वादनात् प्रागेव तण्डुलं प्रत्यक्षीकुर्मः 10 वादने विकारविशिष्टस्य तण्डुलस्य तण्डुलं प्रत्यक्षीकुर्मः प्राप्यकर्मविषये तावत् फलं तस्मिन् समये भवति परन्तु फलस्य आश्रयः सः तत् कर्मकारकं फलस्य आश्रयः वा न वा इति अन्यः कोऽपि ज्ञातुं न शक्नोति इदानीं देवदत्तः कटं करोति 10 वादने यज्ञदत्तः कटं पश्यति देवदत्तः तण्डुलं पचति 10 वादने यज्ञदत्तः ओदनं पश्यति देवदत्तः ग्रामं गच्छति
दशवादने देवदत्तः ग्रामं गतः दशवादने यज्ञदत्तः ग्रामं दृष्ट्वा अस्मिन् ग्रामे देवदत्तः आगतः वा न वा इति वक्तुं न शक्नोति ग्रामं गतः ग्रामं यतः तदेव तत्र निर्वर्त्यकर्मणि विकारः भवति निर्वर्त्यकर्मणि तत्र उत्पत्तिं द्रष्टुं शक्नुमः विकार्ये कर्मणि तावत् विकारं द्रष्टुं शक्नुमः प्राप्ये कर्मणि प्राप्तिं द्रष्टुं न शक्नुमः सत्यम् इदानीं ग्रामः पूर्वं कथं विद्यते ग्रामः सिद्धः विद्यते देवदत्तः नववादनात् स्वगृहात् प्रस्थाय नववादने आगच्छन् अस्ति दशवादने ग्रामं प्राप्नोति आम् इदानीं दशवादनं जातं वा तर्हि पाकः जातः दशवादनं जातं वा कटः तावत् उत्पन्नः दशवादनं जातं वा देवदत्तः ग्रामम् आगतः वक्तुं शक्नोति वा दर्शनादनुमानाद्वा तत्प्राप्यमिति कथ्यते इति विद्यते दृष्ट्वा अपि फलं ज्ञातुं न शक्नुमः अनुमानेन अपि फलं ज्ञातुं न शक्नुमः तादृशं यदि कर्म तर्हि यः कर्ता स एव ज्ञातुं प्रभवति इदानीं दशवादनं जातं वा अब्बा ग्रामम् आगतवान् अन्यः कोऽपि न ज्ञातुं शक्नोति तादृश किं नाम प्राप्यं कर्म इति नाम प्रसङ्गादुक्तं भवतु एतत् सर्वं यतो प्रासङ्गिकविषयाः इदानीं प्रकृतः विषयः कः इत्युक्ते सः नववादने कटं कर्तुं प्रारब्धवान् तथापि मया किम् उक्तं किञ्चित् फलमादाय फलस्य आश्रयः कटः इति कृत्वा कटस्य कर्मत्वं द्वितीया सर्वं सङ्गच्छति इति उक्तं भवतु अन्यः कश्चन प्रयोगः इदानीम् इक्त इति प्रत्ययः क्त प्रत्ययः सः प्रत्ययः कदा भवति इति पृष्टे तत्र भूतकाले सः प्रत्ययः भवति कर्मणि भवति कदा कर्तरि अपि कदाचित् भवति कुत्र पश्यतु देवदत्तः घटं कृतवान् तत्र क्तवतु प्रत्ययः देवदत्तः घटं कृतवान् इत्युक्ते भूतकालिकक्रिया भूतकालिक उत्पत्त्यनुकूल व्यापाराश्रयः देवदत्तः इत्येवं तत्र अन्वयः तप्रत्ययेन कर्मकारकमपि निर्दिश्यते देवदत्तेन घटः कृतः नववादने दशवादने देवदत्तः घटं कृतवान् दशवादने वदति देवदत्तः घटं कृतवान् इति वदति दशवादने वदति देवदत्तेन घटः कृतः एवञ्च प्रयोगद्वयं कदा भवति इति पृष्टे व्यापारः समाप्तः स्यात् व्यापारेण फलम् उत्पन्नं स्यात् तस्य फलस्य आश्रयः कर्मकारकं स्यात् तदेव कर्मकारकं तदानीम् अयं प्रयोगः अवगतं वा तप्रत्ययः कर्मणि कुत्र देवदत्तेन घटः कृतः तप्रत्ययः कर्तरि अपि भवति कदा इत्युक्ते अहं तत्र सः ग्रामं गतः गतवान् इत्यर्थे गतः इति प्रयुज्यते कर्तरि तप्रत्ययः अवगतं वा अन्यदुदाहरणम् इदमेव इदानीं प्रकृतम् इदानीं नववादने देवदत्तः कटं कर्तुं प्रारब्धवान् तस्मिन् क्षणे तस्मिन् समये अपि कटस्य कर्मकारकत्वं सिद्ध्यति इति इदानीम् अस्माभिः उक्तं वा परन्तु व्यापारस्य परिसमाप्तिः कदा भवति दशवादने एव तर्हि तस्मिन् तत्र प्रयोगे देवदत्तः कटं करोति इति प्रयोगे नववादने क्तप्रत्ययस्य कर्तरि क्तप्रत्ययस्य कर्मणि क्तप्रत्ययः न कर्तरि क्तप्रत्ययस्य प्रयोगः भवति वा न भवति यतः इदानीमेव व्यापारम् आरब्धवान् सः इक्तप्रत्ययः कदा भवति कर्तरि इक्तप्रत्ययः कर्मणि नास्ति कर्तरि इक्तप्रत्ययः कदा भवति इत्युक्ते कर्तृनिष्ठव्यापारः सम्पूर्णः स्यात्
नववादने गच्छन् अस्ति तर्हि दशवादने एव देवदत्तः ग्रामं गतः इति वक्तुं शक्नुमः नववादने देवदत्तः ग्रामं गतः इति न वक्तुं शक्नुमः ग्रामस्य कर्मत्वं सिद्ध्यति परन्तु तप्रत्ययस्य प्रयोगः न भवति यतः तप्रत्ययः भूतकालिकव्यापारं प्रतिपादयति भूतकालिकव्यापार आश्रयः कर्ता इति तादृशकर्तारं प्रतिपादयति नववादने न भवति किल परन्तु एकः प्रयोगः दृश्यते देवदत्तः नववादने कटं प्रकृतः इत्युक्ते एवम् अर्थः नववादने देवदत्तः कटं कर्तुम् आरब्धवान् इत्यर्थः देवदत्तः नववादने कटं प्रकृतः इति प्रकृतः इत्युक्ते आरब्धवान् परन्तु प्रकृतः इति इक्तप्रत्ययः आरब्धवान् इति अहं वदामि तात्पर्यम् एवमस्ति इति प्रकृतः इत्यत्र इक्तप्रत्ययः भूतकाले तर्हि तत्र प्रकृतः कटम् इत्यत्र कथं वा सः प्रयोगः पश्यतु इति प्रश्नः नववादने कटं प्रकृतः इत्युक्ते तप्रत्ययः कदा भवति भूतकाले भूतकालः नाम कुत्र अन्वयति व्यापारे तर्हि व्यापारे सम्पूर्ण समूह इत्युक्ते तत्र उत्पत्त्यनुकूलः समूहरूपः यः व्यापारः तस्मिन् जाते तस्मिन् भूते एव प्रकृतः इति वक्तुं शक्यते परन्तु सः प्रयोगः विद्यते तस्य समर्थनं कथम् इति पृच्छन्ति तदानीं वदति नववादने एव अनेक अवयवविशिष्टसमूहरूपस्य व्यापारस्य दशवादने एव समाप्तिः तथापि तस्य समूहस्य ये अवान्तर अवयवीभूताः व्यापाराः तेषु कश्चन व्यापारः नववादने समाप्तः किल अनेके इदानीं प्रकृते यथा वा अधिश्रयणम् अधश्रयणम् इति वदामः तद्वत् कटकरणविषयेपि किञ्चित् तत्र तृणादीनाम् आनयनं तेषां कर्तनम् इत्येवम् अवयवाः भवेयुः किल तान् सर्वान् अथवा तेषु व्यापारेषु यं कञ्चन व्यापारं तावत् अवयवीभूतम् अहं दृष्टवान् अतः स च व्यापारः नववादने जातः इति कृत्वा अवयवं प्रत्यक्षीकृतवान् इति कृत्वा समुदायप्रत्यक्षं न मम जातः अपि तु अवयवं प्रत्यक्षीकृतवान् इति कृत्वा अवयवप्रत्यक्षत्वं समुदायप्रत्यक्षत्वेन स्वीकृत्य यद्यपि अवयवस्यैव प्रत्यक्षविषयत्वं जातं तथापि एतादृश अवयवप्रत्यक्षत्वम् आदाय समुदायः अपि प्रत्यक्षीकृतः इति आदाय प्रकृतः कटः इति भूतकालिकप्रयोगः अस्माभिः समर्थ्यते तत् पश्यतु किञ्च अवयवस्य प्रत्यक्षत्वे प्रकृतः कटः इत्यादौ अवयवातीतत्वं नाम अवयवः अतीतः भूतकालिकः इति कारणात् समुदायातीतत्वम् आदाय अवयवः अवयवातीतत्वमेव समुदाये आरोप्य समुदाये अपि अतीतत्वं स्वीक्रियते समुदायातीतत्वमादाय ताद्युपपादनवत् इक्तप्रत्ययस्य उपपादनम् अस्माभिः क्रियते तद्वत् किं भवति सर्वत्र उपपादनवत् अवयवप्रत्यक्षत्वेन अत्रापि किं कुर्यात् अवयवप्रत्यक्षत्वेन समुदायप्रत्यक्षत्वम् आदाय परोक्षे इति प्रयोगः साधुः इति वदेत् इदानीं इतः पूर्वं कः पूर्वपक्षः आगतः इत्युक्ते परोक्षे इत्युक्ते क्रिया यदा परोक्षा विद्यते परोक्षविषया विद्यते तदानीं लिट् इत्येव किल आरब्धं तदानीं कः क्रियायाः प्रत्यक्षत्वं न भवति कदापि तर्हि सदा परोक्षत्वमेव सदा यदि परोक्षत्वं तर्हि परोक्षत्वे सति लिट् इति तावत् अनुपपन्नः इति प्रश्नः कृतः कः ननु क्रिया नाम इयम् अत्यन्तापरिदृष्टा इति उक्तं किल एवं पूर्वप्रश्नः कृतः
तर्हि एवं रीत्या इत्युक्ते अवयवप्रत्यक्षत्वे स्वीकृते समुदायप्रत्यक्षत्वमपि सम्भवति इति चेत् क्रिया नाम इयम् अत्यन्तापरितु इति तावत् भाष्यपूर्वपक्षः असङ्गतः स्यात्। भाष्यपूर्वपक्षः असङ्गतः इति अस्माभिः तथा न समर्थनीयम्। एवञ्च पूर्वपक्ष असङ्गतत्वनिरासाय अस्माभिः किं स्वीकर्तव्यं, सदा यदा कदापि अवयवस्यापि प्रत्यक्षत्वं नास्ति इत्येव अङ्गीकर्तव्यम्। अवगतं? तद्वत् समुदायातीतत्वमायादत्ताद्विपपादनवत् अवयवप्रत्यक्षत्वेन समुदायप्रत्यक्षत्वम् आदाय परोक्षे इत्यस्य चारितार्थ्ये सति भाष्यस्थपूर्वपक्षस्य निर्दलत्वापत्तिः इति अवगतं वा? इति अपरितोषात् मतान्तरमाह। अवगतं वा? अपरितोषात् इत्येवञ्च इदं समाधानम् इदं तावत् उचितं नास्ति इत्यतः इत्युक्ते किं, भाष्यस्य पूर्वपक्षः एव असङ्गतः स्यात्। असङ्गतत्वनिरासाय किं करोति, अन्यथा अर्थवर्णनं करोति। व्यापाराणां न परोक्षत्वं, व्यापाराविष्टसाधनानामेव परोक्षत्वं भाष्यस्य आशयः इत्येवं वदति। समाप्तं वा? श्रीगुरुभ्यो नमः।